ईशदशाङ्गुलम् पुरुषेवेदकं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वशेषाणः यदन्नेनादिरोहति एतावानस्य महिमा अतोऽयमुष्यपूर्णः त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वा भवेत् पुरुषः पादोऽस्येहापवात् पुनः ततो विश्वज्ञक्रामतो शासनानसने अपि तस्मात् विराडजायत विराजो अधिपूरुषः प्रजातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण अविशा देवा यज्ञमतन्वदा वसन्तो अस्यासि राज्यम् ग्रीष्मयुद्वस्वरत्तभिः सप्तस्समिदत्कृताः देवा यज्ञं तन्वानाः अबद्धं पुरुषं पशम् तं यज्ञं बर्हिः च प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारसयश्चये तस्माज्ज्ञा सर्वहुतः संवृतं पृथदाज्यं पुसो गुस्ताकं चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये స్వీట్ బాక్సులు ప్రసాదాలను ముందు తస్మాజ్జ్ఞా సర్వహుతః సంవృతం బృహదాజ్యం పశోగుస్తాకం చక్రే వాయువ్యం అదే అదే రాంగ దగ్గర వచ్చారు కదా అని చెప్పి కొబ్బరికాయ తీసుకోండి స్వీట్ బాక్స్ అది వెనకాల పెడితే తెలియదు ఏమని स्तुपारे सर्वाणि रूपाणि विजित्यधीरः नामानि कृत्वा विवदन् यदास्ते दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रेच्छदस्रः त्वमेवं विद्वान् अमृतः भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः स्थानि धर्माणि प्रथमान्यासन्नो देहनागं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः यद्भस्सम्भूता पृथुम्बे रसाश्च विश्वकर्मणसमवर्तदादि तस्य त्वष्टद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं त्वमेवं नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् त्वमेवं विद्वानमृतः भवति नान्यपन्था विद्यते यनाय प्रजापतिस्य गर्भयन्तः अजायमानो बहुधा विजायतस्य धीरा प्रजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः